दत्तात्रेय वज्रकवचम्। ओम दत्तात्रेयाय शिरः पातु सहस्राब्जेषु संस्थितः फालं पात्वा नसूयेयः चन्द्रमण्डलमज्जगः ऊर्ध्वं मनोमयः पातु हंसं द्विदलपद्मभूः ज्योतिरूपोक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः पोलावत्रिभू पातु पात्पाशेषं ममात्मवित् सर्वात्मा षोडशाराज्यस्थितः स्वात्मावताद्गणम् स्कन्धे चन्द्रानुजा पातु भुजौ पातु कृतादिभूः जत्रणि शत्रुजित् पातु पातु वक्षस्थलं हरि आदितान्तद्वादशारा पद्मगो मरुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदये स्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वे स्थितः स्मृतः हठयोगादियोगज्ञः कुक्षिं पातु कृपानिधिः डकारादिपकारान्तादशार सरसीरुहे नाभिस्थले वर्तमानो नाभिं वह्न्यात्मको वधू वह्नी तत्त्वमयो योगी रक्षदान्मणिपूरकं कटिं कटिस्थब्रह्माण्डवासुदेवात्मको वधू वकारादिलकारान्ता षट्पत्राम्बुजबोधकः जलदत्तमयो योगी स्वाधिष्ठानं ममावतु सिद्धासना समासीना ऊरु सिद्धेश्वरोवतु वादिशान्ता चतुष्पत्रा सरोरः निबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रही पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्गे पात्वावधूतेन्द्रः पात्वाङ्घ्रितीर्थभावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवत् केशवः चर्माचर्माम्बरः पातु रक्तं भक्तिप्रियवतु मांसं मांसकरः पातु मज्जां मज्जात्मकोऽवतु अस्तिनी स्थिरधीः पायान् मेधां वेदाः प्रपालयेत् शुक्रं सुखकरः पातु चित्तं पातु दृढाकृति मनोबुद्धिमहङ्कारं ऋषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पातीश पातु ज्ञानेन्द्रियाण्यजः बन्धून्बन्धोत्तमः पायाचत्रभ्य पातु चत्रजित् गृहारामदनक्षेत्र पुत्रादीन् शङ्करोऽवतु भार्यां प्रकृति पातु स्वाधीन पातु जाराग्निभृत् प्राणान् पातु प्रधानज्ञो भक्ष्याधीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः वसून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विशारः पातु पात्वाग्नेयं मखात्मकः यां यां धर्मात्मकः पातु नैऋत्यां सर्ववैरिवत् वराः पातु वारुण्यां वायव्यां प्राणदोऽवतु कौबेर्यां धनदः पातु पात्वैशान्यां महागुरु ऊर्ध्वं पातु महासिद्धः पात्वा दस्ता जटाधरः रक्षाहीनं तु यातस्थानं रक्षात् आदिमुनीश्वरः।